श्रीगुरुभ्यो नमः। व्याप्तेश्च समञ्जसम् इति व्याप्त्यधिकरणम् इति उच्यते। ओमित्येतदक्षरमुद्गीतमुपासीत इति इदं विषयवाक्यं। पूर्वस्मिन् अधिकरणे प्राणोपासनमित्येकं बृहदारण्यकेऽप्यस्ति छान्दोग्येऽप्यस्ति तत्र समानमिव श्रूयते इति कृत्वा ऐक्यम् आशङ्क्य ऐक्यं नास्ति इति निर्णीतं। तत्र न वा प्रकरणभेदः एवं खलु, न वा सूत्रमासीत्, न वा प्रकरणभेदात् परोवरीयस्त्वादिवत् इति सूत्रमासीत्। प्रकरणभेदो वर्तते इत्युक्त्वा उपास्यमेव एकं न भवति अत्र इत्युक्तं। तत् कथं निर्णीतमासीत् इत्युक्ते छान्दोग्योपनिषदि प्रकरणम् उद्गीतावयवस्य ओङ्कारस्य उपासनप्रकरणमिदम्। एवञ्च तस्मिन्नेव प्रसङ्गे इदम् आगतमिति कृत्वा ओम् इत्येतत् अक्षरम् उद्गीतम् उपासीत इति छान्दोग्ये प्रकरणस्य उपक्रमो वर्तते। तदनुसारेण इदम् उद्गीतावयवस्य ओङ्कारस्य उपासनमिति अवगम्यते इत्यतः प्राणोपासनमेव इदं न भवति, उद्गीतावयवे ओङ्कारे प्राणदृष्टिः कर्तव्या इत्येव तत्र लभ्यते। बृहदारण्यके तु तथा न, बृहदारण्यके तत् प्राणोपासनमेव इति कृत्वा यद्यपि वाक्यानां सादृश्यं वर्तते तथापि इदम् एकम् उपासनं न, किन्तु भिन्नमेव उपासनम् इति निर्णीतम्। इदानीं वस्तुगत्या अत्र निर्णयस्य मुख्यं बीजमासीत् ओम् इत्येतत् अक्षरम् उद्गीतम् उपासीत इति वाक्यं छान्दोग्यस्य आरम्भे वर्तते इति। तस्य वाक्यस्य कोऽर्थः इति एतावता न निर्णीतमस्ति। तदिदानीम् अस्मिन् अधिकरणे निर्णेष्यमाणं विषयं स्वीकृत्य तत्र उक्तं, परन्तु तस्यैव इदानीं निर्णयः न कृतः खलु। तस्य वाक्यस्य प्रकारान्तरेण योजनं न सम्भवति वा इति आक्षेपः सम्भवति। अतः आक्षिप्य तत्परिहाराय इदम् अधिकरणम् आरभ्यते। तस्मात् अत्र इदमेव इदानीं विचार्यते। ओम् इत्येतत् अक्षरम् उद्गीतम् उपासीत इत्यत्र उद्गीतशब्दयोः समानाधिकरण्ये श्रूयमाणे पश्यन्तु, ओम् इत्येतत् अक्षरम् उद्गीतम् उपासीत, अक्षरम् उद्गीतम् उपासीत, उभयमपि द्वितीयान्तं पदम्। ओम् इत्येतत् अक्षरम् उद्गीतम् उपासीत, उभयमपि द्वितीयान्तं पदम्। तर्हि समानविभक्तिकत्वेन समानाधिकरण्यं श्रूयते तयोः पदयोः। श्रूयमाणे अध्यास अपवाद एकत्व विशेषणपक्षाणां प्रतिभानात् कथमोऽत्र पक्षो न्याय्यः स्यात् इति विचारः। अयं मुख्यः विषयः। समानाधिकरण्यं यदा अवगम्यते द्वयोः पदयोः तत् चतुर्धा निरूपयितुं शक्यते। बाधायां समानाधिकरण्यम्, अध्यासे समानाधिकरण्यं, अभेदे समानाधिकरण्यं, विशेषणविशेष्यभावे समानाधिकरण्यम् इति चतुर्धा। एतत् प्रकारचतुष्टयम् अस्मिन् अधिकरणे परीक्ष्यते। तत्र अध्यास अपवाद एकत्व विशेषणपक्षाणां प्रतिभानात् कथमोऽत्र पक्षो न्याय्यः स्यात् इति विचारः। इत्युक्ते अत्र विशेषणविशेष्यभावे एव समानाधिकरण्यम् इति निर्णयः कर्तव्यः। एतदर्थम् अन्ये पक्षाः कुतो न सम्भवन्ति इति विचारणीयमस्ति। एतदर्थं सामान्यतः युष्माभिः इदं चतुर्विधं समानाधिकरण्यम् इत्यस्य स्वरूपम् अवगन्तव्यं। पूर्वमपि एकवारम् उक्तमिति चिन्तयामि। आम्, इयं शुक्तिः इत्यत्र अध्यासे समानाधिकरण्यम्, तत्त्वमसि इत्यत्र ऐक्ये समानाधिकरण्यम्, नीलोघटः इत्यादौ विशेषणविशेष्यभावे समानाधिकरण्यम्। किं लक्षणं वक्तव्यम् इत्युक्ते बाध्यमानतादात्म्योपलक्षित समानविभक्तिक नानानामत्वं, नानानामत्वं, नाम इति प्रातिपदिकं, नानाशब्दत्वं किमपि वदन्तु, समानविभक्तिकत्वं पदे नास्ति खलु, अतः नामत्वम् इति प्रयुज्यते। विभक्त्यन्तं पदं, पदसंज्ञा कदा भवति? विभक्तियोजने खलु भवति। तर्हि नानाविभक्तिकं किं भवति? प्रातिपदिकम् इति। सत्यं,
नानाविभक्तिकत्वं प्रातिपदिकस्य खलु घटते अतः नामशब्दः प्रयुक्तः समानविभक्तिक नाना नामत्वं समानविभक्तिकत्वं प्रातिपदिकस्य एवञ्च प्रातिपदिके समन्वयः समानविभक्तिके प्रातिपदिके नीलो घटः समानविभक्तिकं प्रातिपदिकद्वयं वर्तते नील घट इति नील घट इति प्रातिपदिकद्वयं तत्र समन्वयः तथा बाध्यमानं यत् तादात्म्यम् इदं रजतम् इत्यत्र इदं पदार्थम् इदं रजतम् इत्यत्र इदं पदं रजतपदं समानविभक्तिकं पदद्वयं नाम भ्रमकालीनव्यवहारः स्वीकर्तव्यः भ्रमकालीनव्यवहारे इदं रजतम् इति समानविभक्तिकं पदद्वयं ताभ्यां पदाभ्याम् उक्तौ यौ अर्थौ तयोः इदं पदार्थ रजतपदार्थयोः यत् तादात्म्यं प्रतीयते इदं रजतम् इति तादात्म्यं प्रतीयते तच्च तादात्म्यं पश्चात् नेदं रजतम् इति बाध्यते तर्हि बाध्यमानं तादात्म्यं तत् बाध्यमानतादात्म्य उपलक्षितं यत् बाध्यमानं यत् तादात्म्यं यदा बाधितं चेत् ततः परं तादात्म्यमेव न भवति अतः विशिष्टम् इति अनुक्त्वा उपलक्षितम् इत्युक्तं बाध्यमानं चेत् वस्तुगत्या तन्न भवति किल अतः वस्तुगत्या न भवति इत्यभिप्रेत्य बाध्यमानतादात्म्य उपलक्षित इत्युच्यते बाध्यमानतादात्म्य उपलक्षित समानविभक्तिक नानानामत्वम् इदं रजतम् इत्यनयोः वर्तते इति इदम् एकविधम् अपरविधमपि अस्ति न न न न इदं बाधायां सामानाधिकरण्यम् इत्यस्य इदम् उदाहरणम् अन्यदपि बुद्धिपूर्वक अध्यासोऽपि अत्र ग्राह्यः बुद्धिपूर्वक अध्यासः इदं तु अबुद्धिपूर्वक अध्यासः नेदं रजतम् इति बुद्धिपूर्वक अध्यासो नाम उपासनस्थले शक्यते खलु वस्तुगत्या नास्ति इत्यभिप्रायेण वस्तुगत्या तु नास्ति किल नाम ब्रह्मेत्युपासीत नाम ब्रह्म नाम नाम्नः नाम्नि ब्रह्मदृष्टिः कर्तव्या इत्युच्यते तर्हि नाम्नि ब्रह्मतादात्म्येन ब्रह्मणः तादात्म्येन अध्यासः इदं नाम ब्रह्मैव एवं चिन्तनीयमिति उपदेशः क्रियते उपासनावाक्येषु नाम ब्रह्मेत्युपासीत इत्यादौ नाम्नि ब्रह्मदृष्टिः कर्तव्या इति यदा उच्यते तादात्म्येन ब्रह्मदृष्टिः कर्तव्या इति इदं च तादात्म्यं वस्तुगत्या नास्ति तर्हि बाध्यमानम् इति तावदेव कुतो न बाध्यते इत्युक्ते तावदेव वस्तुगत्या अविद्यमानं वस्तुतः अविद्यमानम् एवं भवताम् आशयस्तु अवगम्यते आहार्यारोपस्तु न बाध्यः न आहार्यारोपस्तु कदापि न बाध्यः तस्य अभिप्रायः कः इत्युक्ते आहार्यारोपं न बाध्यः इत्युक्ते आहार्यारोपस्तु बुद्धिपूर्वकं क्रियमाणः खलु इति कृत्वा बुद्धिपूर्वक एवं चिन्तनीयमिति यावत्पर्यन्तम् इच्छा जायते तावत्पर्यन्तं तत् चिन्तनं भवत्येव इति अर्थः तावदेव वस्तुगत्या तत् तथा नास्ति किल अतः बाध्यते इति वक्तुं शक्यते सः पदार्थः न वर्तते नाम ब्रह्म वा न इति वदति खलु तावदेव इत्यभिप्रायेण बाध्यमानत्वं तस्यापि अस्ति अनेन अभिप्रायेण अस्ति एवञ्च स्वारसिक अध्यासस्थलीयं बुद्धिपूर्वक अध्यासस्थलीयं च द्वेधा बाधायां सामानाधिकरण्यम् इति एकः विषयः एकं जातं द्वितीयं ऐक्ये सामानाधिकरण्यं वस्तुगत्या ऐक्ये सामानाधिकरण्यमेव मुख्यम् अत एव तत्त्वमसि इत्यत्र मुख्यं सामानाधिकरण्यं यदि सम्भवति तर्हि अमुख्यं न स्वीकर्तव्यम् इत्यपि एका युक्तिरुच्यते विशेषणविशेष्यभावः भवतु तद्विशिष्टस्त्वं तद्विशिष्टः सः इति अस्तु इति नोच्यते कुतः विशेषणविशेष्यभावे सामानाधिकरण्यम् इत्यादिकं नाम किं भवति मुख्यं सामानाधिकरण्यं न भवति अतः अखण्डार्थस्थले अखण्डार्थबोधस्थले वस्तुतः एकं वस्तु बुध्यते तत्पदेन त्वंपदेन च लक्षणया एकमेव चिन्मात्रं बुध्यते इति स्थिते एकवस्तुमात्रपर समानविभक्तिक नानानामत्वम् एकवस्तुमात्रपर समानविभक्तिक नानानामत्वं तत्त्वम् इत्यत्र अस्ति तत्त्वम् असि सोऽयं देवदत्तः इत्यादौ वर्तते अखण्डार्थबोधस्थले एतादृशं सामानाधिकरण्यं जातं खलु अनन्तरं बाधायां सामानाधिकरण्यम् ऐक्ये सामानाधिकरण्यं
अध्यासे सामानाधिकरण्यम् उक्तं बाधायां सामानाधिकरण्यं नोक्तं किञ्चित् शब्दप्रयोगः अन्यथा कृतः इति भाति पूर्वम् अध्यासे सामानाधिकरण्यमेव उक्तं तत्र बाधोऽपि अस्ति इति कृत्वा बाधायां सामानाधिकरण्यम् इति न वक्तव्यं तथा मया किञ्चित् भ्रमणं जातमिति भाति पूर्वं यदुक्तं तद् अध्यासे सामानाधिकरण्यम् एवं तद् बाधो वर्तते तत्र परन्तु बाधं प्रतिपादयितुं तद् वाक्यं नोक्तं खलु इदं रजतमिति वाक्यमादाय खलु अस्माभिश्चिन्त्यते तद् अवश्यं बाध्यते इति कृत्वा बाधायां सामानाधिकरण्यं न कुतः इदं रजतम् इति वाक्यं बाधं प्रतिपादयितुं नागतम् अध्यासं प्रतिपादयितुमेव आगतम् अध्यासकालीना बुद्धिः सा अतः बाधायां सामानाधिकरण्यम् इति किं वक्तव्यं योऽयं स्थाणुः सः पुमान् इति पुमान् सः न सः पुमान् न पुमान् अत्रैव उच्यतां यदिदं रजतं तत् शुक्तिरेव यदिदं रजतं तत् शुक्तिरेव इति उच्यते खलु रजतत्वेन यत्त्वया दृश्यते तद् रजतं न किन्तु शुक्तिरेव इदं बाधायां सामानाधिकरणं तर्हि तदेव ममैव भ्रमणं जातं परिवर्त्य वक्तव्यं बाधा बाध्यमानतादात्म्योपलक्षित समानविभक्तिकनानानामत्वमिति अत्र वक्तव्यं बाधायां सामानाधिकरण्यस्य लक्षणम् अध्यासे सामानाधिकरण्यस्य लक्षणम् अध्यस्यमानतादात्म्योपलक्षित समानविभक्तिकनानानामत्वम् इदानीं क्लेशः एव नास्ति इदानीं भवतः प्रश्नः अपि नास्ति अन्यथा भवतः प्रश्नः कथञ्चित् मया उक्तः तद्भ्रान्त्या उक्तं तत्र बाधो नास्ति खलु इति बाधो मास्तु सत्यं खलु इदानीं स्पष्टं जातम् इदानीम् इतः परं क्लेशः नास्ति किञ्चित् अनालोच्य आगतम् अध्यस्यमानतादात्म्योपलक्षित समानविभक्तिकनानानामत्वम् अध्यासश्च द्वेधा बुद्धिपूर्वकः अबुद्धिपूर्वकश्च तदेव तत्र इदं रजतम् इत्यत्र योजनीयम् इदानीं तु यदिदं रजतं सा तत् शुक्तिरेव इत्यत्र बाध्यमानतादात्म्यं यथा बाधः इदानीं प्रतिपाद्यते सः शुक्तिरेव इत्युक्ते कोऽर्थः रजतं न इत्यर्थः रजततादात्म्यं बाधितम् इति अत्र अभिप्रायः एवं किल यदिदं रजतं तत् शुक्तिरेव इति वदतः कः अभिप्रायः इदं तादात्म्यं बाध्यमेव इत्यभिप्रायः तादात्म्यस्य बाधं बोधयितुं खलु इदं वाक्यं प्रयुज्यते तस्मात् बाध्यमानतादात्म्य उपलक्षित बाध्यमानं यत् तादात्म्यं शुक्तिरजतयोस्तादात्म्यं उपलक्षितपदस्य कृत्यं पूर्वोक्तमेव तत्सर्वं परिवर्तनीयं नास्ति परन्तु अध्यासे तादात्म्यम् इत्यस्य लक्षणं मया बाधायां सामानाधिकरण्यस्य लक्षणं तत्र अन्यथा उक्तं तावत् एवञ्च एतत् त्रितयं जातम् एतत् व्यतिरिक्तं यत् तादात्म्यं तद् विशेषणविशेष्यभावे तादात्म्यं सामानाधिकरण्यम् इत्युक्ते व्यावृत्त्यर्थं वा निर्धारणार्थं वा यत् पदान्तरं प्रयुज्यते तत्र विशेषणविशेष्यभावे सामानाधिकरण्यमिति विशेषणं किमर्थं प्रयुज्यते इत्युक्ते इतरव्यावृत्त्यर्थं निर्धारणं तत्र कश्चित् गुणः तत्र अस्त्येव इति विशिष्य प्रतिपादनं तत्र व्यावर्तनविवक्षा न भवति कदाचित् नाम अन्ययोगव्यावृत्तिः अयोगव्यावृत्तिः इत्युच्यते अयोगव्यावृत्तिः निर्धारणम् इत्युच्यते सः गुणः कस्यचित् पुरुषस्य स्तुतिः क्रियते एते एवं विधाः इति उच्यते अन्यस्य सः गुणः नास्ति इति प्रतिपादने तात्पर्यं नास्ति एतस्य तु सः विशेषेण वर्तते इति प्रतिपादने तात्पर्यम् एवं भवति किल इदमपि विशेषणमेव अन्यस्य नास्ति वा इति पृष्टे अन्यस्य अस्तु मया नास्ति इत्युक्तं वा अस्य तु वर्तते इत्युक्तं एवम् उच्यते खलु तर्हि निर्धारणं प्रयोजनं तर्हि निर्धारणप्रयोजन अयोगव्यावर्तक अन्ययोगव्यावर्तक अन्यतर विशेषण विशिष्टं विशेषण विशिष्ट अर्थप्रतिपादक समानविभक्तिक नानानामत्वम् इति विशेषणविशेष्यभावे सामानाधिकरण्यम् अथवा सारल्येन वक्तव्यं चेत् यत् पूर्वोक्तत्रितय व्यतिरिक्तं यत् सामानाधिकरण्यं तत् विशेषणविशेष्यभावे सामानाधिकरण्यम् इत्यपि वक्तुं शक्यते एतावत् मनसि स्थापयन्तु इदानीम्
अधिकरणं पठामः एतावत् अपेक्षते अत्र इदानीं भाष्यकारैः केचन दृष्टान्ताः विलक्षणाः प्रदीयन्ते ततः पूर्वं स्वातन्त्र्येण वयं किञ्चित् चिन्तयामः ओम् इत्येतत् अक्षरम् उद्गीतम् उपासीत अत्र ओम् इत्येतत् अक्षरम् एकः पदार्थः ओङ्कारः एकः पदार्थः उद्गीतः अपरः पदार्थः अनयोः पदयोः सामानाधिकरण्यं श्रूयते अत्र ऐक्यसामानाधिकरण्यं सङ्गच्छते वा अवश्यं न सङ्गच्छते इदम् अखण्डार्थबोधस्तु अत्र न विवक्षितः एकवस्तुमात्रपर बोधस्तु तथा न विवक्षितः बाधायां सामानाधिकरण्यम् उच्यते चेत् कः अभिप्रायः स्यात् इत्युक्ते योऽयम् ओङ्कारः सः ओङ्कारो न किन्तु उद्गीत एव इति स्यात् योऽयम् ओङ्कारः सः ओङ्कारो न किन्तु उद्गीत एव इदमपि अत्र न विवक्षितं यतः तस्य उपयोगो नास्ति अत्र एवं कथनस्य क्षणं तदेव वक्तव्यं अध्यासे सामानाधिकरण्यम् इत्युच्यते चेत् तद्वयमेव सम्भाव्यते अध्यासे सामानाधिकरण्यम् अथवा विशेषणविशेष्यभावे सामानाधिकरण्यम् एतद्वयमेव अत्र सम्भाव्यते तत्र अध्यासे सामानाधिकरण्यम् इति पूर्वपक्षः तत् खण्डयित्वा विशेषणविशेष्यभावे सामानाधिकरण्यम् इति सिद्धान्तश्च उच्यतां पश्यतु अध्यासे सामानाधिकरण्यमिति पक्षे अत्र तु बुद्धिपूर्वक अध्यासो वक्तव्यः इदं रजतमितिवत् अध्यासो न एतत्तु इदन्तु उपासनाप्रकरणं तर्हि बुद्धिपूर्वक अध्यासो वक्तव्यः अध्यासे सामानाधिकरण्यं यदि उच्यते तर्हि किं भवति ओङ्कारः उद्गीतः इत्युक्ते ओङ्कारः उद्गीतत्वेन चिन्तनीयः इति खलु आयाति नाम ब्रह्म इतिवत् ओङ्कारः उद्गीतः इत्युच्यमाने उद्गीतपदे लक्षण कथं लक्षण इत्युक्ते ओङ्कारस्तु उद्गीतो न भवति किल वस्तुगत्या न भवति तर्हि उद्गीतपदस्य उद्गीतत्वप्रकारकदृष्टिविषयः इति वक्तव्यं नाम ब्रह्म इत्युक्ते नाम ब्रह्मत्वप्रकारकदृष्टिविषयः इति वक्तव्यम् अन्यथा अन्वयो न भवति नाम बाधा तत्र योग्यता न भवति अभेदान्वये यतः पश्यन्तु नामार्थयोः अभेदसम्बन्धेन अन्वयः इति नियमो वर्तते इति कृत्वा भवता यत्किमपि सामानाधिकरण्यं विवक्षिताम् अन्वयस्तु अभेदसम्बन्धेनैव अभेदसम्बन्धेन अन्वययोग्यः अर्थः तत्र लक्षणया आनेतव्यः एवं किल क्रियते राजपुरुषः इत्यत्र पुरुषे अभेदसम्बन्धेन अन्वययोग्यः अर्थः राजपदेन लक्षितः राजसम्बन्धी इति अन्वयस्तु अभेदेनैव कर्तव्यः सः शाब्दबोधमर्यादासः तर्हि किं भवति यत्किमपि चतुर्विधेषु सामानाधिकरण्येषु यत्किमपि भवतु शाब्दमर्यादया अन्वयस्तु अभेदसम्बन्धेनैव अन्वयः अतः तदर्थं किं कर्तव्यम् ओम् इत्येतत् अक्षरम् उद्गीतम् इत्यत्र अभेदान्वयः एकः अपेक्षते तर्हि ओङ्कार उद्गीतपदार्थयोः अभेदसम्बन्धेन अन्वयाय किं कर्तव्यम् अत्र अध्यासे सामानाधिकरण्यविवक्षायाम् उद्गीतः इत्यस्य उद्गीतत्वप्रकारकदृष्टिविषयः इति पर्यन्तं लक्षणया अर्थो वक्तव्यः तर्हि गौरवं तस्मात् तद् योजयितुं शक्यते दुर्योजं न परन्तु लक्षणा स्वीकृत्य योजनीया इति क्लेशो वर्तते अतः सिद्धान्तिना किमुक्तं विशेषणविशेष्यभावे सामानाधिकरण्यम् इत्युक्तं विशेषणविशेष्यभावे सामानाधिकरण्यं चेत् कथम् इत्युक्ते उद्गीतशब्दस्य उद्गीतावयवः इत्यर्थः उद्गीतावयवभूतः ओङ्कारः इत्यर्थः वक्तुं शक्यते उद्गीतशब्दस्य उद्गीतावयवः इत्यर्थः उद्गीतावयवभूतः ओङ्कारः इत्येवम् अर्थो वक्तुं शक्यते इति उक्तम् इदानीमपि सा शङ्का तिष्ठति उद्गीतशब्दस्य उद्गीतावयवः इति कथम् अर्थः लक्षणां विना सापि लक्षणा एव खलु इति शङ्का भवति उद्गीतावयवः इत्यस्य अभिप्रायकः इति पुनः मया न वक्तव्यं भवद्भिः ज्ञायते परन्तु उद्गीतशब्दस्य नाम घटः इति शब्दस्य घटावयवः इति अर्थो नास्ति किल घटशब्देन कपालस्य बोधः अपेक्षते चेत् लक्षणा एव अपेक्षते घटशब्दस्य घटत्वावच्छिन्ने एव शक्तिः स्व अवयवे शक्तिर्नास्ति यद्यपि अवयवविशिष्टपदार्थः सः परन्तु अवयवस्य अवयवत्वेन रूपेण उपस्थापनाय लक्षणा एव अपेक्षते
इतिवत् उद्गीतस्य उद्गीतशब्दस्य उद्गीतावयवे अवयवपरत्वं यदि वक्तव्यं लक्षणा एव वक्तव्या इति तर्हि को विशेषः पूर्वपक्षे सिद्धान्ते च लक्षण एव इति स्थिते भाष्यकारैः उक्तं लक्षणायामपि सन्निकर्षविप्रकर्षो भवतः इति लक्षणायामपि सापि लक्षणा इमपि लक्षणा तथापि तत्र शक्यसम्बन्धः यदा वर्ण्यते तदा परम्परासम्बन्धो वा साक्षात् सम्बन्धो वा यदि साक्षात् सम्बन्धेन लक्षणा सम्भवति सा न्याय्या इदानीं पश्यन्तु उद्गीतशब्दस्य उद्गीतत्वप्रकारकदृष्टिविषयः इति लक्षणया अर्थकथनापेक्षया उद्गीतावयवः इति लक्षणायां लाघवं वर्तते खलु अतः एतेन न्यायेन उद्गीतावयवः इति अर्थो लभ्यते एवञ्च इदानीम् इदं वाक्यं एवञ्च तथा सिद्धान्तः कृतः इदम् अवगन्तव्यम् एवञ्च सिद्धान्तो जातः अयमेव सिद्धान्तः वक्ष्यते मया सर्वम् उक्तम् इदानीम् अधिकरणस्य सर्वोऽपि विषयः उक्तः भाष्यं पठित्वा योजनीयं तावदेव भाष्ये तु अन्यानि कानिचित् उदाहरणानि दत्तानि तेषां गतिः वक्तव्या तावदेव अधिकरणस्य तु विषयः एतावानेव इदानीं किम् अन्यत् किमपि वक्तुमारब्धम् सत्यम् एवञ्च लक्षणायां लाघवं वर्तते यद्यपि उभयत्र लक्षणैव पूर्वपक्षेपि लक्षणा अपेक्षते सिद्धान्तेपि अपेक्षते परन्तु किञ्चित् लाघवं पुरस्कृत्य सिद्धान्तः स्वीकृतः ओङ्कारस्य उद्गीतावयवभूतः ओङ्कारः इति परन्तु इदानीम् इदं वाक्यम् उपासनापरं खलु वक्तव्यम् उपासनाविधायकमिति वक्तव्यम् उपासनाविधायकमिति वक्तव्यं चेत् तत्र दृष्टिविषयः इति अर्थः अपेक्षते किल इत्युक्ते अपेक्षते परन्तु तदर्थम् उद्गीतपदे लक्षणा नापेक्षते उपासीता इति पृथक् अस्ति किल उपासीता इति धात्वर्थः एव साक्षात् अस्ति धातुरेव अस्ति तस्मात् उद्गीतशब्दस्य लक्षणां विनैव उपासना दृष्टिविषयः तत्र पूर्वपक्षिणा किमुक्तम् उद्गीतशब्दस्य उद्गीतत्वप्रकारकदृष्टिविषयः इति सः अर्थः मास्तु उद्गीतावयवः इत्येव तत्र लक्षणा क्रियताम् इदानीम् अन्ततो गत्वा पर्यवसितार्थः कः उद्गीतावयवम् ओङ्कारम् उपासीत इत्येव उपासनरूपः अर्थः दृष्टिः दृष्टिप्रक्षेपः सर्वस्य सम्बन्धो भवति सर्वस्य सम्बन्धो भवति एवं लभ्यते एव इति कृत्वा धातुरेव तदर्थं वर्तते इति आयातम् वस्तुगत्या किं भवति इतः परम् अनेके ओङ्कारस्य उद्गीतावयवस्यैव ओङ्कारस्य उपासना प्रकारविशेषाः अनेके छान्दोग्योपनिषदि इतः परं वक्ष्यन्ते तेषां सर्वेषामपि इदम् उत्पत्तिवाक्यमितिवत् वर्तते इदं वाक्यम् उद्गीतावयवस्य ओङ्कारस्य उपासनम् इतः परं विधीयते इति वाक्यवत् अस्ति इदम् अत्र सर्वेषाम् उपासनावाक्यानाम् इदम् उत्पत्तिवाक्यम् एवमेव उच्यतां क्लेशो नास्ति दोषो नास्ति उत्पत्तिविधिः उच्यते खलु इतः परम् अस्यैव अवान्तरविशेषाः अनेके वक्ष्यन्ते तेषां सर्वेषाम् ओङ्कार उद्गीतावयवभूतस्य ओङ्कारस्य अनेकविधानि उपासनानि वैविध्यं कुतः इत्युक्ते प्रक्षेप्तव्याः विशेषाः अन्ये अन्ये भवन्ति फलानि च भिद्यन्ते एवम् इत्येव सिद्धान्तः तेन को लाभः इत्युक्ते ओङ्कारावयवस्य उद्गीतावयवस्य ओङ्कारस्य उपासनं विधीयते इत्यर्थो लभ्यते तदेव लभ्यते यस्य कस्यचित् ओङ्कारस्य न ओङ्कारस्य विशेषस्य कर्माङ्गभूतमिदम् उपासनं कर्माङ्गसम्बन्धि उपासनमिदं कर्माङ्गभूतं न कर्माङ्गसम्बन्धि उपासनम् इदम् उपासनं न कर्माङ्गं फलविशेषोद्देशेन विधीयते एतस्य उपासनस्य अनुष्ठाने कर्मणः वैगुण्यं नास्ति यः फलविशेषम् इच्छति तेन एवं कर्तव्यम् इत्येव तथा नास्ति तथा नायाति तथा नास्ति एवमेव वैलक्षण्यमपि अस्ति सत्यं तत्सर्वं वाक्यान्तरेण एवञ्च वक्ष्यमाणानां सर्वेषाम् उपासनानां
ओम् ओम् इत्येतदक्षरमुद्गीतमुपासीत इत्यायम् उत्पत्तिविधिः इति भवति। एकः सन्देहः तदानीं स्यात्। यदा उत्पत्तिविधिः इत्युच्यते तदा उत्पत्तिविध्यैक्ये कर्मैक्यम् इति भविष्यति। एक एव उत्पत्तिविधिः चेत् एकमेव कर्म, उत्पत्तिविधिभेदे कर्मभेदः इति नियमः वर्तते किल। तथा च किं भविष्यति, इदं वक्ष्यमाणानां सर्वेषाम् उपासनानाम् अयमेकः उत्पत्तिविधिश्चेत् तेषाम् उपासनानां परस्परं भेदो न स्यात्। इतः परं वक्ष्यमाणानि बहूनि उपासनानि तेषां परस्परं भेदो न स्यात् इति काचित् शङ्का उदेति। उत्पत्तिविध्यैक्ये कर्मैक्यम् इति अत्र समाधानम् एवं नियम एव नास्ति। परिमळे उक्तमिदं दीक्षितेन्द्रैः, एवं नियमो नास्ति। उत्पत्तिविध्यैक्ये कर्मैक्यम् इति एकं नियमो नास्ति। बहुत्र अस्य व्यभिचारो वर्तते। एकं व्यभिचारस्थलं प्रदर्शयामि। यदाग्नेयोष्टाकपालः इति वाक्यं। यदाग्नेयोष्टाकपालः अमावास्यायां च पौर्णमास्यां च इति वर्तते खलु। तर्हि दर्शे पौर्णमास्यां च कर्तव्ययोः द्वयोः आग्नेययागयोः उत्पत्तिवाक्यमिदम् एकमेव। तथापि दर्शे कर्तव्यः यः आग्नेययागः पौर्णमास्यां कर्तव्यश्च आग्नेययागः भिन्नः। एवं तयोः परस्परभेदो वर्तते। उत्पत्तिवाक्यम् एकम्। एवञ्च उत्पत्तिवाक्य ऐक्ये कर्म ऐक्यम् इति नास्ति नियमः। एतावत् पर्याप्तम् इदानीम्। एवञ्च न कोऽपि दोषः। तथा च दर्शपूर्णमासौ इति एकं कर्म, एतत् सर्वं समुच्चित्य दर्शपूर्णमासशब्देन शब्दिताः तदस्तु परन्तु दर्शपूर्णमासशब्देन गृह्यमाणानि षट् कर्माणि वर्तन्ते इति वक्तव्यं खलु भवता। तदर्थम् आग्नेयद्वयम् अपेक्षते खलु। तदुच्यते। आग्नेयद्वयं पृथगेव अस्ति। तदेव दर्शपूर्णमासौ इति एकया दर्शपूर्णमासौ इति वस्तुगत्या एकं कर्म इति न, षण्णां कर्मणां समुच्चयः। समुच्चित्य फलजनकत्वम् उक्तं तावदेव। दर्शपूर्णमासौ इति षडेव कर्माणि, षण्णां समुच्चित्य फलसाधनत्वमात्रम् उक्तं। तत्र अधिकारविधिवाक्यं प्रमाणं तावदेव। अतः दर्शपूर्णमासवाक्यम् एकं कर्म इत्यपि नापेक्षते। कर्मषट्कमेव भवतु तत्र। यागषट्कं न कोऽपि विरोधः। यागषट्कस्य एकं फलं तत्र स्वातन्त्र्येण अनुष्ठानं च नास्ति। तस्य दर्शमात्रं कृत्वा विरमति इति न सम्भवति तावदेव। इदानीं पठामः। समाप्यते, तत्र क्लेशो नास्ति। विषयस्तु सर्वोऽपि जातः। तत्र अध्यासो नाम द्वयोर्वस्तुनोः अनिवर्तितायामेव अन्यतरबुद्धौ अन्यतरबुद्धिरध्यस्यते। यस्मिन् इतरबुद्धिरध्यस्यते अनुवर्तते एव तस्मिन् तद्बुद्धिः अध्यस्तेतरबुद्धावपि। पश्यन्तु, इदं भाष्यकारैः अध्यासो नाम इत्युक्त्वा प्रकृतोपयोगितया इदं लक्षणमुक्तम्। अध्यासे सामानाधिकरण्यमित्यस्य सामान्यलक्षणम् इदं न। प्रकृतोपयोगितया इत्युक्ते उपासनस्थलीयं यः अध्यासः बुद्धिपूर्वक अध्यासस्थले तत्र किं भवति, अनिवर्तितायामेव अन्यतरबुद्धौ नाम ब्रह्मेत्युपासीत इत्यत्र नाम्नि ब्रह्मदृष्टिः यदा क्रियते तदा नामदृष्टिः न त्यज्यते। सालग्रामे विष्णुबुद्धिर् यदा क्रियते तदा सालग्राम इति विस्मर्यते इति नास्ति, सालग्राम इति ज्ञायते। तर्हि सालग्रामत्वेन बुद्धौ अनुवर्तमानायां सत्यामेव तत्र विष्णुबुद्धिरध्यस्यते इति वद उक्तम्। तत्रत्य प्रकृतोपयोगितया तदुभयसाधारणम्। अधस्मिंस्तद्बुद्धिः इति उभयसाधारणं, बुद्धिपूर्वकं वा अबुद्धिपूर्वकं वा भवतु उभयसाधारणम्। इदं तु प्रकृतोपयोगितया अनेन लक्षणेन तन्न सङ्गृह्यते। कुतः, तत्र तु रजतबुद्धिर्यदा अनुवर्तते तदा शुक्तिबुद्धिर्न भवति, शुक्तिबुद्धिर्यदा अनुवर्तते रजतबुद्धिर्न भवति। पश्यन्तु, द्वयोर्वस्तुनोः अनिवर्तितायामेव अन्यतरबुद्धौ अनिवर्तितायाम् अनुवर्तमानायामेव इत्यर्थः। अनिवर्तितायामेव अन्यतरबुद्धौ अन्यतरबुद्धिरध्यस्यते। यस्मिन् इतरबुद्धिरध्यस्यते अनुवर्तते एव तस्मिन् तद्बुद्धिः अध्यस्त इतरबुद्धावपि पश्यामः। यथा नाम्नि ब्रह्मबुद्धौ अध्यस्यमानायामपि तत्र योजनं क्रियते स्वयं। पश्यन्तु, द्वयोर्वस्तुनोः नाम ब्रह्मणोः अनिवर्तितायामेव अन्यतरबुद्धौ नामत्वप्रकारकबुद्धौ
नाम्नि नामत्वप्रकारकबुद्धौ अनुवर्तमानायामेव अन्यतरबुद्धिः ब्रह्मबुद्धिः अध्यस्यते। यस्मिन् इतरबुद्धिरध्यस्यते यस्मिन् नाम्नि इतरबुद्धिः ब्रह्मबुद्धिरध्यस्यते अनुवर्तते एव तस्मिन् तद्बुद्धिः नामबुद्धिः जातम्। अध्यस्त इतरबुद्धावपि अध्यस्त ब्रह्मबुद्धावपि यथा नाम्नि ब्रह्मबुद्धौ अध्यस्यमानायामपि अनुवर्तते एव नामबुद्धिः न ब्रह्मबुद्ध्या निवर्तते। यथा वा प्रतिमादिषु विष्णुआदिबुद्ध्यध्यासः तदपि स्पष्टं प्रसिद्धम्। एवम् इहापि अक्षरे उद्गीतबुद्धिरध्यस्यते उद्गीते वा अक्षरबुद्धिरिति इति अध्यासे सामानाधिकरण्यपक्षे उभयथा स्वीकर्तव्यम्। अक्षरे उद्गीतबुद्धिः ओङ्कारे ओङ्कारः उद्गीतत्वेन चिन्तनीयः इति वा उद्गीतः ओङ्कारत्वेन चिन्तनीयः इति वा उभयोर्मध्ये एकं स्यात्। तर्हि किं कर्तव्यं? द्वयोर्मध्ये किं विनिगमकं किमस्ति? ओमित्येतद् अक्षरम् उद्गीतम् उपासीत इत्यस्ति। ओमित्येतद् अक्षरम् उद्गीतम् उपासीत तावदेव अस्ति। तद् इति कुत्र ओमिति इत्यत्र गतं तत्र गतं सत्यम्। ओमिति एतद् अक्षरम् उद्गीतम् उपासीत इत्यत्रैव सामानाधिकरण्यम्। अक्षरं किम् इति स्पष्टीकरणाय शब्दनिर्देशाय इति शब्दः तावदेव, तेन उपयोगो नास्ति। तर्हि ओम् इत्येतद् अक्षरम् उद्गीतम् उपासीत इत्येव। तर्हि इदानीम् अध्यासपक्षे किं निर्णेतव्यं? पूर्वपक्षः उपसंहरणीयः खलु। अध्यासे उद्गीतत्वबुद्धिर्वा उद्गीते अध्यासत्वबुद्धिर्वा उद्गीते ओङ्कारत्वबुद्धिर्वा अक्षरत्वबुद्धिर्वा अक्षरे ओङ्कारत्वबुद्धिर्वा उद्गीतत्वबुद्धिर्वा बुद्धिर्वा समीचीनं। तत् कुतः? भवता सम्यक् उक्तम्। अक्षरे उद्गीतबुद्धिरध्यस्यते इत्युक्तं भाष्यते। उपक्रमन्यायेन उपक्रमस्थपदे लक्षणामाभूत् असञ्जातविरोधित्वन्यायेन लक्षणा कर्तव्या खलु। तर्हि यद्दृष्टिरध्यस्यते तद्वाचकपदे लक्षणा कर्तव्या। उद्गीतत्वदृष्टिः ओङ्कारे कर्तव्या चेत् उद्गीतपदे लक्षणा, ओङ्कारत्वदृष्टिः उद्गीते कर्तव्या चेत् ओङ्कारपदे लक्षणा। एवं दृष्टिविषयः इति लक्षणीयः भवति। तर्हि किं कुर्मः इत्युक्ते यदि किञ्चित् विनिगमकम् अपेक्ष्यते तर्हि उपक्रमाधिकरणन्यायेन प्रथमश्रुतं पदं परित्यज्य द्वितीयपदे लक्षणा भवतु इति एवं रीत्या ओङ्कारे उद्गीतदृष्टिः कर्तव्या इति वाक्यार्थः इति पूर्वपक्षः कर्तुं शक्यते। ओङ्कारः उद्गीतत्वेन चिन्तनीयः, ओङ्कारः उद्गीतत्वप्रकारकदृष्टिविषयः इति कर्तव्यम् इति। इदम् अयं पूर्वपक्षः इति साक्षात् अत्र नोक्तं भाष्यकारैः। भाष्यकारेषु एवं चतुर्षु पक्षेषु निर्धारणे कारणाभावात् अनिर्धारणमिति अनियमः इत्यादाय पूर्वपक्षः कृतः। वस्तुगत्या तत्र अस्मिन्नेव पक्षे भाष्यकाराणां तात्पर्यमिति लभ्यते, तदा अनन्तरं पश्यामः। इदानीम् अपवादो नाम यत्र कस्मिंश्चित् वस्तुनि पूर्वनिविष्टायां मिथ्याबुद्धौ निश्चितायां पश्चादुपजायमाना यथार्था बुद्धिः पूर्वनिविष्टायाः मिथ्याबुद्धेः निवर्तिका भवति इति। कस्मिंश्चित् वस्तुनि पूर्वनिविष्टायां पूर्वोत्पन्नायाम् इत्यर्थः। पूर्वनिविष्टा मिथ्याबुद्धिः इत्युक्ते पूर्वोत्पन्ना मिथ्याबुद्धिः इत्यर्थः। पूर्वोत्पन्नायां मिथ्याबुद्धौ निश्चितायां, मिथ्याबुद्धौ निश्चितायाम् इत्युक्ते मिथ्याबुद्धित्वेन निश्चितायां पूर्वोत्पन्ना बुद्धिः मिथ्यात्वे निश्चिते इति वक्तव्ये एवं लिखितं। पूर्वोत्पन्नायां मिथ्याबुद्धौ मिथ्याबुद्धित्वेन निश्चितायां पश्चादुपजायमाना यथार्था बुद्धिः पूर्वनिविष्टायाः मिथ्याबुद्धेः पूर्वोत्पन्नायाः मिथ्याबुद्धेः निवर्तिका भवति। यदिदं रजतं सा शुक्तिः स्पष्टं। यथा देहेन्द्रियसङ्घाते आत्मबुद्धिः आत्मन्येव आत्मबुद्ध्या पश्चाद्भाविन्या तत्त्वमसि इत्यनया अनया यथार्थबुद्ध्या निवर्त्यते इति। अत्र किं जातं? तत्त्वमसि वाक्यं बाधायां सामानाधिकरण्यमिति पक्षे योजितम्। उभयत्रापि योजनमस्ति भाष्यकारे। एतदादाय केचन पण्डिताः तत्त्वमसि इत्यस्य बाधायां सामानाधिकरण्यमेव भाष्यकाराणां विवक्षितम् इति वदन्ति। तदा युक्तं। कुतः? तेषाम् उभयमपि सम्मतमेव।
तत्रापि ऐक्यसामानाधिकरणमेव तेषां मुख्यपक्षः। इदं तु किञ्चित् उदाहर्तव्यं, किमपि उदाहर्तव्यमिति उदाहरणं तावदेव। अत्र विशिष्य इदम् अयं सन्दर्भस्तु तत्त्वमसि वाक्यस्य बाधायां सामानाधिकरण्यमेव विवक्षितमिति प्रतिपादनाय आगतसन्दर्भोऽपि नास्ति। किमपि उदाहर्तव्यमिति उदाहृतं तावदेव। तर्हि परन्तु अत्र तु उक्तं तदेव, उभयथा योजयितुं शक्यते। कथं वाक्यार्थबोधे वैलक्षण्यं भवति इत्युक्ते तत्त्वमसि इत्यत्र यदि बाधायां सामानाधिकरण्यं तर्हि त्वं पदार्थः उद्देश्य क्रियतां। त्वं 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 न, किन्तु तदेव। त्वं न इत्युक्ते देहेन्द्रियसङ्घातसहितो न, किन्तु तदेव शुद्ध एव इति अर्थो वक्तव्यः। तत्पदार्थ ऐक्यं विधीयते त्वं पदार्थम् उद्दिश्य इति वक्तव्यं। बाधायां सामानाधिकरण्यं त्वं न तदेव इति अर्थो वक्तव्यः। लक्षणादिकल्पनेपि किञ्चित् वैलक्षण्यं भवति। तद्वदेव त्वम् इत्यनेन संसारी गृह्यते। संसारित्वविशिष्टवेषेण यत् संसारित्वेन रूपेण यः तव उपलभ्यते त्वं पदार्थः सः संसारित्वविशिष्टो न, किन्तु असंसारी एव इत्यर्थः वक्तव्यः। एवं बाधायां सामानाधिकरण्यपक्षे तर्हि तत् लक्षणाकल्पनेपि किञ्चित् वैलक्षण्यं भवति। एवमेव जहदजल्लक्षणा न, एवं रूपेण अर्थवर्णने तत्र लक्षणाकल्पने लाघवं नास्ति। अतः इदं तत्त्वमसि इत्यत्र ऐक्ये सामानाधिकरण्यं सम्भवति चेत् तथैव वक्तव्यं। बाधायां सामानाधिकरण्ये अर्थे कोऽपि विरोधो नास्ति, परन्तु लाघवेन ऐक्ये सामानाधिकरण्यमेव विवक्षितं भाष्यकाराणाम् इत्येव। इदं तु प्रसङ्गात् उक्तम्, अत्र योजयितुं न शक्यते न, योजयितुं शक्यते खलु। एवञ्च इदं स्पष्टम्। इदानीं लौकिकम् उदाहरणमपि उच्यते। यथा वा दिग्भ्रमादिबुद्धिः, दिग् अन्यथा दिग्भ्रान्तिबुद्धिः दिग् याथात्म्यबुद्ध्या निवर्त्यते। इयं प्राची इति, या इयं प्राची इति मया प्रतिपन्ना सा प्राची न इति प्रतीचि इति बुध्यते खलु। तद्वदेव एवम् इहापि प्रकृते योज्यते चेत् कथं भवति? अक्षरबुद्ध्या उद्गीतबुद्धिर्निवर्त्यते। अक्षरबुद्ध्या उद्गीतबुद्धिर्निवर्त्यते, उद्गीतबुद्ध्या वा अक्षरबुद्धिः इति। यदिदम् अक्षरं तदक्षरं न, किन्तु उद्गीत एव। अथवा योऽयम् उद्गीतः सः उद्गीतो न, किन्तु अक्षरमेव इति स्यात्। एकत्वं तु अक्षर उद्गीतशब्दयोः अनतिरिक्तार्थवृत्तित्वम्। अक्षरशब्देन उद्गीतशब्देन च एक एव पदार्थः विवक्षितः इति यदि भवति तर्हि ऐक्ये सामानाधिकरणम् इति। तदर्थं किम् उदाहरणम् उच्यते? यथा द्विजोत्तमो ब्राह्मणो भूमिदेवः इति। अत्रापि विलक्षणमेव दृष्टान्तः दत्तः, विलक्षण एव। तत्त्वमसि इत्यादिकं दातुं शक्यते, भाष्यकारैः दत्तं स्थलं तदपि योजयितुं शक्यते। पश्यन्तु, यथा द्विजोत्तमो ब्राह्मणो भूमिदेवः इति। इदं कथमिव इत्युक्ते कोशवाक्ये विद्यमानं पदत्रयं मिलित्वा एकवाक्यता सम्पादिता चेत् कथं भवति तद्वत् अत्र व्यावृत्तिर्न विवक्षिता। तत्र विशेषणविशेष्यभावः अत्र प्रतीयते खलु वस्तुगत्या। द्विजोत्तमो ब्राह्मणो भूमिदेवः, द्विजोत्तमो ब्राह्मणो भूमिदेवः इति वाक्ये इदं विशेषणविशेष्यभावे सामानाधिकरण्यं नीलोघटः इति वदेव अस्ति। अत्र कथम् ऐक्ये सामानाधिकरण्यम् इति शङ्का भवति, परन्तु तथा न। अत्र विशेषणविशेष्यभावे सामानाधिकरण्यं कथम् उचितम्? सम्यक्, ब्राह्मणस्य द्विजोत्तमत्वं भूमिदेवत्वम् इति एतद्वयं विशेषणं, ब्राह्मण इति विशेष्यम् एवं कर्तुं शक्यते इति भवतां भाति किल, परन्तु तथा न शक्यते। कुतः? तत्र मुख्यं विशेषणत्वं कदा सङ्गच्छते इत्युक्ते अन्यव्यावर्तकत्वे सत्ये वा इति मुख्यं विशेषणत्वं तत्रैव। अत एव विशेषणत्वं वस्तुगत्या द्वेधा भवति। इदं तु किञ्चित् कृत्वा चिन्तया एव योजनीयम्। अत्र अयोगव्यावृत्त्यर्थम् इत्युक्ते सम्भवति, परन्तु अन्ययोगव्यावर्तकमेव विशेषणं मुख्यं विशेषणं। वस्तुगत्या विशेषणम् अन्ययोगव्यावर्तकं भवेत्, अन्यव्यावर्तकं भवेत्। इतरव्यावर्तकत्वम् अत्र सङ्गच्छते वा इति प्रथमतः परीक्षणीयम्। इतरव्यावर्तकत्वं न सङ्गच्छते चेत् विशेषणविशेष्यभावः न वस्तुगत्या मुख्यो न भवति इत्येव प्रतीयते।
इति अभिप्रायः। आम् आम् तत्र तु सजातीयव्यावर्तकत्वं वा सजातीयविजातीयसकलव्यावर्तकत्वं वा इति तत्र विचारः कृतः। इदानीं पश्यतु अत्र ब्राह्मण इति विशेष्यमिति भवता चिन्त्यते चेत् किं तस्य विशेष्यत्वे किं प्रयोजकं तदेव विशेष्यवाचकं पदमिति कथं निर्णीयते। सामान्यतः नैयायिकवासनया उच्येत जाति तद्भिन्नप्रवृत्तिनिमित्तकानां शब्दानां मध्ये जातिप्रवृत्तिनिमित्तकस्य विशेष्यत्वम् इत्यादिकं परन्तु तदपि प्रायिकमेव तदपेक्षया वस्तुगत्या किं वक्तव्यं जातिप्रवृत्तिनिमित्तकं वा अन्यप्रवृत्तिनिमित्तकं वा इत्यपेक्षया व्यावर्तनयोग्य अर्थोपस्थापकं पदं विशेष्यपदं व्यावर्तक पदार्थोपस्थापकं पदं विशेषणपदं ज्ञायते खलु। नीलो घटः अत्र घटः व्यावर्त्यः इतरेभ्यः घटेभ्यः व्यावर्त्यः तर्हि व्यावर्त्यपदार्थविशेषोपस्थापकं पदं विशेष्यपदं व्यावर्तकधर्मोपस्थापकं पदं विशेषणपदम् एवं यदि पदद्वयं लभ्यते तत्र विशेषणविशेषभावे सामानाधिकरण्यमिति वक्तव्यम्। तर्हि न शक्यते एवं सत्यं सत्यम् आम् तदेव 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 तदा एव वस्तुगत्या एवम् अपेक्षते। एतादृशपदसन्दर्भो वर्तते चेत् विशेषणविशेषभावे सामानाधिकरण्यमिति लभ्यते। इदानीं ब्राह्मणपदं व्यावर्त्यमिति मन्यताम् केन इदानीं व्यावर्तकधर्मः कः उपस्थाप्यते द्विजोत्तमशब्देन भूमिदेवशब्देन च इति उच्यताम्। द्विजोत्तमशब्देन भूमिदेवशब्देन च ब्राह्मणस्य व्यावर्तकधर्मः कः उपस्थाप्यते ब्राह्मणपदेन सर्वो ब्राह्मणः उपस्थितः इति मन्यताम्। सर्वोऽपि ब्राह्मणत्वावच्छिन्ने उपस्थिते तस्य व्यावर्तकः कः धर्मः अत्र द्विजोत्तमशब्देन प्रतीयते इति उच्यताम्। न प्रतीयते। किं भवति द्विजाः त्रयः त्रैवर्णिकाः द्विजाः द्विजेषु उत्तमः सर्वोऽपि ब्राह्मणः द्विजेषु उत्तमत्वं नाम भवता वेदाध्यायित्वम् इति विशेषणम् उक्तं वा मन्यतां। बहूनां व्यावृत्तिर्जाता वेदाध्यायी अयं वेदाध्यायी ब्राह्मणः अवेदाध्यायिनां व्यावृत्तिर्जाता। द्विजोत्तमः इत्युक्ते ब्राह्मणत्वावच्छिन्नः सर्वोऽपि द्विजेषु उत्तमः त्रिषु इति खलु सिद्ध्यति। द्विजानां त्रयाणां मध्ये ब्राह्मणक्षत्रियविशां मध्ये ब्राह्मणः कयाचित् रीत्या उत्कृष्टः इति उच्यते इत्येव। द्विजशब्देन त्रैवर्णिका स्वीकर्तव्या एव न प्रमाणं नास्ति। द्विजत्वं नाम उपनयनवत्वम् इदमेव द्विजत्वं। द्विः जायते इत्युक्ते उपनयनेन खलु द्विः जायते। तन्न उपनयनवत्वम् इति मया उक्तम्। उपनयनवत्वं द्विजशब्दस्य तन्न योगरूढं पदम् उपनयनवत्वेन द्विजत्वं वक्तव्यं। किञ्चित् द्विः उत्पद्यते तावन्मात्रम्। अत्र वस्तुगत्या मुख्या उत्पत्तिरेव नास्ति खलु। मुख्या उत्पत्तिर्वा संस्कारविशेषः। तर्हि उपनयनवत्वेन द्विजपदं प्रयुज्यते। उपनयनवत्वं त्रयाणां वर्तते इति स्थिते तेषु केनचित् कारणेन ब्राह्मणस्य उत्कृष्टत्वम् उच्यते। इदं च उत्कृष्टत्वं सर्वेषु ब्राह्मणत्वावच्छिन्ने सर्वत्र वर्तते इति स्थिते ब्राह्मणपदेन उपस्थितः यावान् अर्थः तस्य व्यावर्तकः धर्मः अत्र उक्तो वा। कः ब्राह्मणः व्यावर्तते भोः तद् ब्राह्मणपदेन जातम् अवगतं वा। आलोचयतु। ब्राह्मणपदेन उपस्थितस्य एकदेशस्य सङ्कोचः कृतो वा। नीलो घटः इत्यत्र घटपदेन उपस्थितस्य मध्ये रक्तघटस्य व्यावृत्तिर्जाता नीलपदेन तद् तत्र अस्ति वा नास्ति। एवं भूमिदेवः इत्यत्रापि तुल्यं भूमिदेवत्वं सर्वेषां वर्तते। भूमौ देवत्वेन व्यवहारयोग्यः श्रुत्यादिना व्यवहृतः इति भूमौ देवत्वेन श्रुत्यादिना व्यवह्रियमाणः इति कस्मिंश्चित् अर्थे भूमिदेवः इति पदं तत् सर्वेषां सम्भवति इति एवं रीत्या विवक्षा।
एवं रीत्या अनया तथा च किं जातं ब्राह्मणपदेन उपस्थापितस्य अर्थस्य व्यावर्तकः न कोऽपि धर्मः समभिव्याहृतपदाभ्यां नोपस्थाप्यते इति स्थिते इदं वस्तुतो विशेषणं न भवति। अतः यद्यपि मया पूर्वोक्तरीत्या तत्र अयोगव्यावर्तकं विशेषणं तु इदं भवत्येव, अयोगव्यावर्तकं तु भवति इति स्थिते अयोगव्यावर्तकत्वाभिप्रायेण विशेषणविशेष्यभावे सामानाधिकरण्यम् अत्र योजयितुं शक्यते एव। तथापि अयोगव्यावर्तकं विशेषणं मुख्यं विशेषणं न इत्यभिप्रायेण भाष्यकारैः इदम् उक्तम् इति व्याख्यादिषु उक्तं वर्तते। तावदेव। यदि नो चेत् इदम् उदाहरणं त्यक्त्वा अन्यदेव किञ्चित् ऐक्ये सामानाधिकरण्यं सोऽयं देवदत्तः इति वा तत्त्वमसि इति वा उदाहर्तव्यं। तावदेव। विशेषणं पुनः सर्ववेदव्यापिनः ओमित्येतस्याक्षरस्य ग्रहणप्रसङ्गे औद्गात्रविषयस्य समर्पणम् इति। अत्र विशेषणविशेष्यभावे सामानाधिकरण्यं चेत् किं भवति इत्युक्ते अत्र सूत्रार्थः सूचितः। पश्यन्तु, विशेषणविशेष्यभावे सामानाधिकरण्यमित्येव खलु सिद्धान्ते अस्ति। व्याप्तेश्च समञ्जसम् इति सूत्रम्। अस्य कः सम्बन्धः अस्य सिद्धान्तस्य? विशेषणविशेष्यभावे सामानाधिकरण्यमेव इह विवक्षितम् इत्यस्य सिद्धान्तस्य कथनाय व्याप्तेश्च समञ्जसम् इति सूत्रं कथम् उपयुज्यते इत्युक्ते एवं विवक्षा वर्तते। समञ्जसं विशेषणविशेष्यभावपक्षे एव इह समञ्जसः। कुतः? ओङ्कारस्य सर्ववेदव्याप्तत्वात्। सर्ववेदव्यापिनः ओमित्येतस्य अक्षरस्य ओङ्कारस्तु ओङ्कारसम्बन्धं विना कोऽपि मन्त्रः न प्रयुज्यते। सर्वदा ओङ्कारसम्बन्धस्तु सर्वत्र प्रतिमन्त्रम् ओङ्कारः योजयितुं शक्यते। तर्हि ओङ्कारस्य सर्ववेदव्याप्तत्वात् ओङ्कारस्तु सर्वव्यापकः वर्तते, सर्ववेदे सम्बद्धः। तर्हि ओङ्कारस्य उपासनं कर्तव्यम् इत्युक्ते कस्य ओङ्कारस्य इति जिज्ञासा स्वारसिकी। उद्गीतशब्दस्तु प्रयुज्यमानः सर्ववेदव्यापिनः ओङ्कारस्य व्यावर्तनाय उपयुज्यते वा? उपयुज्यते च। तर्हि ओङ्कारेण किं व्यावर्त्यते? उद्गीतशब्देन किं व्यावर्त्यते इत्युक्ते उद्गीतावयवः। उद्गात्रा प्रयुज्यमानः ओङ्कारः। उद्गीतावयवो नाम उद्गीतस्य आलापनकाले उद्गात्रा प्रयुज्यमानः ओङ्कारः, न तु सर्वोऽपि ओङ्कारः। एवञ्च व्यावर्तकधर्मापेक्षः अयं भवति ओङ्कारः। ओम् इत्येतद् अक्षरं व्यावर्तकधर्मापेक्षं व्यावृत्त्यपेक्षं वर्तते। व्यावर्तकधर्मश्च उद्गीतशब्देन उपस्थाप्यते वा? उपस्थाप्यते च। तस्मात् समञ्जसं भवति इदं। विशेषणविशेष्यभावपक्षः समञ्जसो वर्तते, लक्षणालाघवाच्च समञ्जसो वर्तते इति एवं सूत्रार्थः। तदेव इदानीं पूर्वपक्षकाले एव सूचितं। विशेषणं पुनः सर्ववेदव्यापिनः ओम् इत्येतस्य अक्षरस्य ग्रहणप्रसङ्गे औद्गात्रविषयस्य समर्पणम्। ओम् इत्येतस्य अक्षरस्य सर्ववेदव्यापिनः अत्र ओङ्कारस्य उपासनं ओम् इत्येतद् अक्षरम् उपासीत इति एतावन्मात्रं यदि उच्येत तर्हि सर्ववेदव्यापिनः ओङ्कारस्य उपासनम् इह विवक्षितं। यथा माण्डूक्ये तथैव। कः ओङ्कारः? यः कोऽपि ओङ्कारः इति ओङ्कारः ओङ्कारः तावदेव। माण्डूक्ये ओङ्कारोपासनम् उक्तं खलु। किं कठे उक्तं खलु? ओम् इत्येतत् किञ्चित् अस्ति। ओम् इत्येतत् बहुत्र अग्रे आगच्छति च। सर्वम् ओङ्कारोपासनस्यैव सम्बद्धं। तत्र कः ओङ्कारः? विशिष्य उद्गात्रा प्रयुज्यमानः ओङ्कारः इति नास्ति, ओङ्कारः तावदेव। तर्हि प्रकृतेपि तथैव इति प्राप्ते तथा न। प्रकृते तु इदं कर्माङ्गावबद्धोपासनं। तर्हि उद्गात्रा प्रयुज्यमानः ओम् इत्येतस्य अक्षरस्य ग्रहणप्रसङ्गे सर्ववेदव्यापिनः ग्रहणप्रसङ्गे औद्गात्रविषयस्य समर्पणम्। औद्गात्रविषयः इत्युक्ते उद्गात्रः प्रयुज्यमानः उद्गात्रप्रयोगविषयः औद्गात्रम्। इदम् औद्गात्रं समाख्या। हौत्रम् उच्यते खलु, हौत्रम् आध्वर्यवम् इति लौकिकी समाख्या। औद्गात्रविषयः अयम् ओङ्कारः भवति इति कृत्वा समर्पणं। तदेव इदानीं समर्प्यते। यथा नीलं यदुत्पलं तदानय एवम् इहापि इत्युक्ते रक्तोत्पलस्य आनयनं यावर्त्यते। एवम् इहापि उद्गीतो यः ओङ्कारः तमुपासीत इति। यथा श्रुतमुक्तम् उद्गीतो यः ओङ्कारः उद्गीतावयवः इति अभिप्रायः। एतावता सिद्धान्तस्तु नोक्तः, सिद्धान्तः सूचितः तावदेव।
एवम् एतस्मिन् सामानाधिकरण्यवाक्ये विमृश्यमाने सामानाधिकरण्यवाक्यं सामानाधिकरण्येन योजनीयं वाक्यं पदद्वय सामानाधिकरण्यमादाय योजनीयं वाक्यम् अस्मिन् वाक्ये विमृश्यमाने एते पक्षात् प्रतिभान्ति तत्र अन्यतरनिर्धारणे कारणाभावात् अनिर्धारणप्राप्तौ इदमुच्यते अनियमेन यत्किमपि भवतु इत्येवं प्राप्ते इदमुच्यते व्याप्तेश्च समञ्जसमिति च शब्दोऽयं सुशब्दस्थाननिवेशी च इत्युक्ते तु इत्यर्थः प्रकृते त्वर्थः विवक्षितः पक्षत्रयं व्यावर्तनप्रयोजनः तदिह त्रयः पक्षाः तावद्याः इति पर्युदस्यन्ते पूर्वोक्ताः पक्षाः दोषयुक्ताः तावद्याः दोषयुक्ताः त्याज्याः इति कृत्वा पर्युदस्यन्ते त्यज्यन्ते विशेषणपक्ष एकः निरवध्यः इति उपादीयते स एव युज्यते इति निर्दुष्टत्वात् स एव उपादीयते तत्र अध्यासे तावत् कुतः इति सावध्यत्वं निरूप्यते इदानीम् अध्यासे तावत् यद्बुद्धिः इतरत्र अध्यस्यते तत् शब्दस्य लक्षणावृत्तित्वं प्रसज्येत यद्वृत्तित्वम् इतरत्र तच्छब्दस्य इतरत्र अध्यस्यते नाम यद्बुद्धित्वम् इत्युक्ते उद्गीतबुद्धित्वम् ओङ्कारे अध्यस्यते उद्गीतबुद्धित्वं नाम उद्गीतत्वप्रकारकदृष्टिविषयत्वम् उद्गीतत्वम् इति वा उद्गीतत्वम् अध्यस्यते तथा भवति यद्बुद्धित्वं नाम उद्गीतत्वं कर्तव्यत्वेन प्रतिपाद्यते इत्यर्थः अस्तु यद्बुद्धिः इतरत्र अध्यस्यते उद्गीतबुद्धिः ओङ्कारे अध्यस्यते तत्र तच्छब्दस्य लक्षणा भवति उद्गीतशब्दस्य लक्षणा भवति प्रसज्येत तत् फलं च कल्प्येत तस्य फलं च कल्पनीयं भवति उपासनाया फलं च कल्पनीयं श्रूयते एव फलम् आपयिताः वै कामानां भवति इत्यादि इति चेत् फलं तु कल्पनीयं न अत्र उपासनस्य फलम् अग्रे वक्ष्यते किल इति चेत् न तस्य अन्यफलत्वा तस्य तु इदानीम् आपयिताः वै कामानां भवति तत्र अनेके गुणाः उक्ताः तेषां गुणानां चिन्तनस्य तत्फलं न तु ओङ्कार उद्गीतामयमे ओङ्कारे उद्गीतत्वचिन्तनस्य फलम् अवगतं वा इदमपि फलभेदो वर्तते अत्र पूर्वपक्षे उद्गीतत्वप्रकारेण ओङ्कारश्चिन्तनीयः इत्युक्ते तस्य फलं वक्तव्यं तच्च नोक्तं श्रुतौ तदिदानीं भवता एव विश्वजिन्यायेन कल्पनीयं स्यात् आपयिताः वै कामानां भवति इति तु इतः परम् ओङ्कारो उपासनविशेषाः अनेके उक्ताः तत्र अन्ये अनेके गुणाः चिन्तनीयत्वेन उक्ताः तेषां गुणानां चिन्तनस्य तत्फलमुक्तं तत्र न तु ओङ्कारे उद्गीतत्वचिन्तनस्य फलम् अतः श्रूयते एव फलम् आपयिताः वै कामानां भवति इत्यादि इति चेत् न तस्य अन्यफलत्वात् आप्त्यादिदृष्टिफलं हि तद् न उद्गीताध्यासफलम् आपयिताः वै कामानां भवति आप्तित्वेन ओङ्कारश्चिन्तनीयः अवयवभूतः ओङ्कारः व्याप्तः इति चिन्तनीयं तेन सः यः चिन्तयति सः व्याप्तो भवति एवं रूपेण फलमुच्यते तर्हि आप्तित्वेन चिन्तनस्य तत्फलं न तु उद्गीतत्वचिन्तनस्य फलम् तस्मात् अत्र कल्पनागौरवं वर्तते इति कृत्वा अयं पक्षः त्यक्तः अपवादेपि समानः फलाभावः अपवादपक्षः उच्यते चेत् तत्रापि फलं वक्तव्यं मिथ्याज्ञाननिवृत्तिः फलमिति चेत् तत्र यद् रजतं सा शुक्तिरेव इत्युक्ते रजतत्वेन या बुद्धिः तस्याः निवृत्तिः फलमुच्यते खलु तद्वदेव अत्र फलम् उच्यतां वक्तुं शक्यते वा योऽयम् ओङ्कारः यदिदम् अक्षरं स अक्षरं न किन्तु उद्गीत एव इत्युक्ते इदानीम् अक्षरे विपरीतं जातं वस्तुगत्या ओङ्कारः अक्षरं तन्न इति भविष्यति तद् विपरीतं खलु आगतम् ओङ्कारस्तु वस्तुगत्या अक्षरं न इति कस्यचित् भ्रमः कल्पनीयः एवम् ओङ्कारः वस्तुगत्या अक्षरं प्रमां निवर्त्य भ्रमः आनीतः इति स्यात् विपरीतं चिन्त्यते चेदपि विपरीतमस्तु ओङ्कारस्तु वस्तुगत्या उद्गीतो न अक्षरं खलु तर्हि उद्गीते ओङ्कारत्व दृष्टिः क्रियते उद्गीतः उद्गीतो न ओङ्कारः इदानीमपि सम्यक् न उद्गीतस्तु उद्गीत एव अतः किमपि आयातं तदा एतदपि कल्पयितुं न शक्यते
अपवादेपि समान एव फलाभावः मिथ्याज्ञाननिवृत्तिः फलमिति चेन्न पुरुषार्थोपयोग अनवगमात् इत्युक्ते किं भवति ओहो भवता न ज्ञायते ओङ्कारः अक्षरं वा अथवा उद्गीतो वा इति भवता न ज्ञायते श्रुत्या उपदिश्यते तत् स्वीक्रियताम् इत्युक्ते लोकात् अस्माकं कः भ्रमो वर्तते ओङ्कारः अक्षरम् ओङ्कारः इति एकम् अक्षरम् इति भ्रमो वर्तते लोकसिद्धं तं तव भ्रमं विनिवर्त्य श्रुतिरेव बोधयति यथा जीवस्य जीवत्वं विनिवर्त्य ब्रह्मैक्यं बोधयति किल श्रुतिः तद्वत् ओङ्कारस्तु अक्षरम् इति लोकात् तव भ्रमं प्राप्तः तथा न ओङ्कारस्तु उद्गीत एव इति श्रुतिरुपदिशति इति स्वीक्रियताम् इत्युक्ते न पुरुषार्थोपयोगानवगमात् तेन कः पुरुषार्थः श्रुत्या विवक्षितः जीवस्य जीवत्वं विनिवर्त्य ब्रह्म ऐक्य उपदेशेन झटिति प्रयोजनं वक्ष्यति प्रयोजनरूपं तात्पर्यलिङ्गं तत्र वर्तते तद् किं तात्पर्यलिङ्गं श्रुत्या उक्तं किमपि नोक्तं किं फलमुक्तम् अस्तु तेन दया मिथ्याज्ञानं निवर्त्य किं भवति इत्युच्यते स्वर्गो भवति इति वा मोक्षो भवति इति वा किमपि उक्तं वा ओङ्कारः अक्षरम् इति तव यत् ज्ञानं तद् भ्रम एव अस्तु मम भ्रम एव ओङ्कारस्तु अक्षरं न किं तर्हि उद्गीतः अस्तु एतेन किं कर्तव्यं इतः परं नोक्तं खलु तथा चिन्तनीयम् इत्युक्ते चिन्तनार्थं तत्त्वज्ञानम् अपेक्षते इति नास्ति चिन्तनीयं चेत् चिन्तनीयमिति वक्तव्यं तावदेव एवञ्च लोकव्यवहारेण ओङ्कारः इति एकम् अक्षरम् इति मया गृहीतमस्ति तत् न उद्गीत एव इति इदानीं श्रुतेरुपदेशं श्रुत्वा किं मम फलं सांसारिकं फलं वा अन्यादृशं फलं वा किमपि नोच्यते तस्मात् फलाभावस्तु तत्रापि स्पष्टः अवगतं वा न चेदं न च कदाचिदपि ओङ्कारात् ओङ्कारबुद्धिर्निवर्तते तदपि एवं भवता उक्तमिति कृत्वा लोके ओङ्कारात् ओङ्कारबुद्धिर्निवर्तते वा वस्तुगत्या ओङ्कारः ओङ्कारो न उद्गीत एव इति श्रुतं श्रावितम् इति कृत्वा लोके इदानीम् ओङ्कारात् ओङ्कारबुद्धिर्निवर्तते वा इदानीं न निवर्तते मोक्षकाले निवर्तते इति वक्तव्यं तत्त्वमसि स्थले तत्रापि प्रष्टव्यं तत्त्वमसि इति उपदिष्टं नाहं जीवः किन्तु परमात्मैव इति श्रुतम् इदानीं जीवबुद्धिर्निवर्तते वा न निवर्तते खलु तद्वदेव अस्तु इति न प्रष्टव्यं मोक्षकाले निवर्तते इदं तद् कदा निवर्तनीयं तर्हि मोक्षकाले वा अनेन मोक्षोपयोगी उपदेशः कृतो वा तथाविधं प्रकरणं वा इदं नास्ति तस्मात् तदपि चिन्तयितुं न शक्यते प्रयोजनं चिन्तयितुं न शक्यते न चेदं वाक्यं वस्तुतत्त्वप्रतिपादनपरम् इदं किं वस्तुतत्त्वप्रतिपादनपरे सन्दर्भे पठितं वा न उपासनप्रकरणे पठितम् उपासनाविधिपरत्वात् यदि वस्तुतत्त्वोपदेशपरे प्रकरणे पठितं स्यात् चेत् किञ्चित् मोक्षाख्यं प्रयोजनं प्रकल्प्य संसारदशायां तव एवं बुद्धिर्न निवर्तते यद्यपि मोक्षदशायां तु निवर्तिष्यते इति कल्पयितुं शक्यते स्म तदप्यत्र न सम्भवति इत्याशयः नापि एकत्वपत्र पक्षः सङ्गच्छते निष्प्रयोजनं हि तदा शब्दद्वयोच्चारणं स्यात् एकेनैव विवक्षितार्थसमर्पणात् नापि एकत्वपक्षः सङ्गच्छते निष्प्रयोजनं हि तदा शब्दद्वयोच्चारणं स्यात् एकेनैव विवक्षितार्थसमर्पणात् ऐक्ये सामानाधिकरण्यं चेत् इदं खण्डनं किञ्चित् आलोचनीयम् ऐक्ये सामानाधिकरण्यं तत्त्वमसि इत्यादि स्थले दृष्टं तत्र पदद्वयस्य उपयोगः अस्ति किल ऐक्ये सामानाधिकरण्यविवक्षायां पदद्वयं व्यर्थं स्यात् इति प्रष्टुं शक्यते वा इत्युक्ते न शक्यते सामान्यतः न शक्यते कुतः कदा न शक्यते कदा उपयुज्यते तर्हि व्यावर्त्यं वर्तते चेत् तत्त्वमसि इत्यत्र पदद्वयप्रयोगस्य बहुधा प्रयोजनं वयं निरूपयितुं शक्नुमः अतः तत्र तथा अस्तु परन्तु भाष्यकारे किमुक्तम् इत्युक्ते तैः दर्शितम् उदाहरणम् अभिप्रेत्य उक्तम् अत्र द्विजोत्तमो ब्राह्मणो भूमिदेवः इतिवद् अस्ति इति विवक्षा चेत् तत्र तु ब्राह्मणः भूमिदेवः द्विजोत्तमः एकमेव पदं प्रयोक्तव्यं पदत्रयस्य प्रयोगस्य प्रयोजनं नास्ति तद्वद् अत्र स्यात् इति उक्तं तावदेव तत्त्वमसि इत्यादिरीत्या यदि उच्यते तर्हि प्रकारान्तरेण प्रयोजनं वक्तुं शक्यते तादृशं प्रयोजनम् अत्र सम्भवति वा इत्युक्ते तदपि सम्भवति तत्त्वमसि स्थले यथा पदद्वयोच्चारणस्य प्रयोजनं वर्ण्यते तद्वदपि अत्र वक्तुं न शक्यते एकेनैव विवक्षितार्थसमर्पणात् न च हौत्रविषये आध्वर्यविषये वा अक्षरे ओङ्कारशब्दवाच्ये उद्गीतशब्दप्रसिद्धिरस्ति तदपि नास्ति
उद्गीतशब्दप्रसक्ति प्रसिद्धिर्नास्ति नापि सकलायां साम्नः द्वितीयायां भक्तौ उद्गीतशब्दवाच्यायाम् ओङ्कारशब्दप्रसिद्धिः येन अनतिरिक्तार्थता स्यात् अतिरिक्तार्थता एव नास्ति अर्थभेदः कश्चन अपेक्षते खलु भूमिदेवः ब्राह्मणः द्विजोत्तमः एक एव अर्थः अत्र तु पदत्रयप्रयोगः व्यर्थः स्यात् यतः उद्गीतशब्दस्य एकत्रैव प्रसिद्धिः अन्यत्र प्रसिद्धिर्नास्ति हौत्रविषये होत्रा प्रयुज्यमाने कुत्रचित् ओङ्कारे उद्गीतशब्दस्य प्रसिद्धिरस्ति वा नास्ति हौत्रविषये वा आध्वर्यविषये वा अक्षरे होत्रा प्रयुज्यमाने कस्मिंश्चित् अक्षरे अध्वर्युणा प्रयुज्यमाने कस्मिंश्चित् अक्षरे उद्गीतशब्दः उच्यते वा नास्ति नापि सकलायां साम्नः द्वितीयायां भक्तौ सकलायां साम्नः सकलायां नापि सकलायां साम्नः द्वितीयायां भक्तौ साम्नः सकलायां द्वितीयायां भक्तौ साम्नः द्वितीया भक्ति कः का उद्गीतः प्रथमा भक्तिः प्रस्तावादिभक्तिः प्रस्तावभक्तिः प्रतिहारभक्तिः उपद्रवभक्तिः प्रस्तावः प्रतिहारः उपद्रवः निधनम् इत्यादिषु चतुर्षु भक्तिषु चतसृषु भक्तिषु सामावेवभूतेषु उद्गीतशब्दस्य प्रसिद्धिर्नास्ति तर्हि उद्गीतशब्दस्य कुत्र प्रसिद्धिः एकत्रैव सकलायां साम्नः सकलायां द्वितीयादिभक्तौ साम्नः सकलायां भक्तौ सकला उद्गीतशब्दवाच्यायाम् ओङ्कारशब्दप्रसिद्धिरस्ति नापि साम्नः सकलायां भक्तौ तत्र विरामकर्तव्यो वा इति भाति साम्नः सकलायां भक्तौ अपि उद्गीतशब्दप्रसिद्धिर्नास्ति उद्गीतशब्दवाच्यायां अत्र कश्चित् क्लेशः प्रतीयते वस्तुकृत्या किं विवक्षितं विवक्षितार्थत्वम् अन्ततो गत्वा उद्गीतशब्दस्तु एकत्रैव प्रसिद्धः उद्गीतावयवे उद्गात्रा प्रयुज्यमाने ओङ्कारे उद्गीतशब्दः प्रयोक्तुं शक्यते तत्र ओङ्कारशब्दस्य विशिष्य उद्गीतशब्दवाच्यायाम् उद्गीतशब्दवाच्यः यः पदार्थः तस्य ओङ्कारशब्दस्य प्रसिद्धिर्नास्ति ओङ्कारशब्दस्य वाच्यार्थः कः नाम अतिरिक्तार्थता उच्यते अनतिरिक्तार्थता नास्ति इति उच्यते अत्र यदि अनतिरिक्तार्थता स्यात् तर्हि ऐक्ये सामानाधिकरण्यं वक्तुं शक्येत भूमिदेवः ब्राह्मणः इति वदति अत्र तु अतिरिक्तार्थता एव वर्तते इति प्रतिपादयितुम् अयं ग्रन्थः तद् सम्यक् योजयामः पश्यन्तु ओङ्कारशब्दस्य कोऽर्थः वाच्यार्थः कः इत्युक्ते उद्गीतशब्दस्य यो वाच्यार्थः स एव ओङ्कारशब्दस्यापि इति भवति वा ओङ्कारशब्दस्य अन्य एव वाच्यार्थः उद्गीतशब्दस्य कः वाच्यार्थः इत्युक्ते ओङ्कार एव इति नास्ति उद्गात्रा प्रयुज्यमानः भक्तिविशेषः उद्गीतशब्दस्य वाच्यार्थः तावदेव एवञ्च उद्गीतशब्दस्य अन्योर्थः ओङ्कारशब्दस्य अन्योर्थः इति स्थिते अनतिरिक्तार्थता नास्ति किन्तु अतिरिक्तार्थता एव वर्तते तस्मात् ऐक्ये सामानाधिकरण्यम् अत्र न वक्तुं शक्यते इत्येव ग्रन्थतात्पर्यं येन अनतिरिक्तार्थता स्यात् परिशेषात् विशेषणपक्षः परिगृह्यते व्याप्तेः सर्ववेदसाधारण्यात् सर्वव्यापी अक्षरम् इह मा प्रसञ्जी इत्यतः उद्गीतशब्देन अक्षरं विशेष्यते नाम सर्ववेदव्यापी अक्षरम् ओङ्कारः अत्र उपासनायाम् उपास्यत्वेन न विवक्षितः किन्तु उद्गात्रा प्रयुज्यमानः ओङ्कारविशेषः इह विवक्षितः उपास्यत्वेन विवक्षितः इति बोधनाय अत्र किं विशेष्यते ओङ्कारस्य विशेषणं दीयते उद्गीतः इति उद्गीतो नाम उद्गीतावयवः इत्यर्थः कथं नाम उद्गीतावयवभूतः ओङ्कारः गृह्यते इति कथं नाम उद्गीतावयवभूतः ओङ्कारो गृह्येत इति स्वयमेव न गृह्यते विशेषणविशेष्यभावे उच्यमाने सत्येव गृह्यते ननु अस्मिन्नपि पक्षे समाना लक्षणा उद्गीतशब्दस्य अवयवलक्षणार्थत्वात् अत्र सत्यमेव एतत् लक्षणायामपि तु सन्निकर्षविप्रकर्षो भवतः एव मया पूर्वमेव उक्तम् अध्यासपक्षे हि अर्थान्तरबुद्धिः अर्थान्तरे निक्षिप्यते इति विप्रकृष्टा लक्षणा
अर्थान्तरबुद्धिः अर्थान्तरे निक्षिप्यते इत्युक्ते उद्गीतत्वप्रकारकदृष्टिविषयः इत्यर्थे लक्षणा आश्रयणीया भविष्यति। विशेषणपक्षे तु अवयवि वचनेन शब्देन अवयवः समर्प्यते इति सन्निकृष्टा। अवयविवाचकशब्देन अवयवः समर्प्यते, अवयवावयविनोः साक्षात् सम्बन्धो वर्तते इति कृत्वा सन्निकृष्टा लक्षणा। समुदायेषु हि प्रवृत्ताः शब्दाः अवयवेष्वपि प्रवर्तमानाः दृष्टाः पटग्रामादिषु। तत्र इयं सन्निकृष्टा लक्षणा इति कुतः उच्यते? लोकप्रसिद्धिरप्यस्ति। एतादृशलक्षणा पुरस्फूर्तिका लक्षणा भवति। लोकेपि समुदायेषु प्रवृत्ताः शब्दाः अवयवेषु प्रवर्तमानाः दृष्टाः। पटग्रामादिषु इत्युक्ते पटो दग्धः, ग्रामो दग्धः इत्यादि व्यवहाराः भवन्ति। पटस्य एकदेशे दग्धे मम पटो दग्धः, तद्वस्त्रं किमर्थं न धार्यते? सः दग्धः। कथं दग्धः दृश्यते खलु, तस्य एकदेशो दग्धः इत्यर्थः। दग्धं न ध्रियते उच्यते खलु, एकदेशः तत्र दग्धश्चेत् न ध्रियते। पटो दग्धः इति उच्यते, पटस्य एकदेशः खलु दग्धः। तर्हि एकदेशे दग्धे पटो दग्धः इति व्यवहारः वर्तते। तर्हि पटो दग्धः इति कथं? पटशब्दस्य पटावयवे लक्षणा। एवं ग्रामो दग्धः इति, सर्वोऽपि ग्रामो दग्धो वा, एकदेशः दग्धः। एतादृशस्थले स्वारस्यकव्यवहाराः लोके वर्तन्ते लक्षणया एव। तस्मात् तद्वदेव अत्र योजयितुं शक्यते। अतश्च व्याप्तेर्हेतोः ओमित्येतदक्षरम् इत्येतस्य उद्गीतमित्येतद् विशेषणम् इति समञ्जसमेतद् व्याप्तेः, यतः ओङ्कारस्य सर्ववेदव्याप्तः सः इति कृत्वा व्यावर्तकधर्मापेक्षी इति कृत्वा अयञ्च धर्मः उद्गीतशब्देन उपस्थाप्यमानो धर्मः व्यावर्तनाय च समर्थः इति कृत्वा अत्र विशेषणविशेष्यभावपक्षः सङ्गच्छते इति निरवध्यमित्यर्थः।